नमस्कारः। ईपीजी पाठशालायां षोडशे पत्रे विश्वकर्मप्रकाश इत्याख्ये भवतः स्वागतं। गते चतुर्थे पाठे भवता द्विशाल, त्रिशाल, चतुश्शालेति विविधगृहवास्तूनां प्रकाराः, मेरु, मन्दर, कैलास, गज, वृषभ प्रभृति विविधप्रासादवास्तूनां भेदाः एवं द्वारविन्यासाय कालदिङ्निर्धारणम् इति ज्ञाताः। सम्प्रति अस्मिन् पञ्चमे पाठे वास्तुशास्त्रस्य कर्मकाण्डीयः पक्षः कश्चन उद्घाट्यते च, यः ग्रन्थेऽस्मिन् अतिविशदतया स्पष्टतया च निरूपितोऽस्ति। वास्तुनिर्माणाय आदौ शिलान्यासः विधीयते इति सर्वेषाम् अतिरोहितमेव। तत्र शिलान्यासस्य क्रमे आदौ विविधवास्तुपदचक्राणाम् आलेखनं क्रियते। तत्र प्रासादाय 64 वास्तुपदचक्रम्, अथ च गृहाय मुख्यतया 81 वास्तुपदचक्रं विरच्यते। यथा नाम्नैव स्फुटं भवति, 64 वास्तुपदं चक्रं तत् यस्मिन् 64 पदानि कोष्ठानि भवेयुः, अथ च 81 वास्तुपदचक्रं तत् यस्मिन् 81 पदानि कोष्ठानि वा स्युः। तर्हि एतस्मिन् 64 वास्तुपदचक्रे अथवा 81 वास्तुपदचक्रे पदेषु के देवाः कुत्र कुत्र स्थाप्याः इति कश्चन महत्त्वपूर्णः प्रश्नः विद्यते अयं, यः अस्मिन् ग्रन्थे विशदतया उपस्थापितः अस्ति। पाठेऽस्मिन् भवान् न केवलं देवानां स्थापनपदम् अध्येष्यते, प्रत्युत तेषां स्थापनाय कः वर्णः प्रयोक्तव्यः, नाम पदेषु कस्य कस्य वर्णस्य स्थापना क्रियते चेत् तस्य देवस्य स्थापना भवेत् इति ज्ञातुं शक्यते। अथ च तेन वर्णेन सह स्थापनकाले अथवा स्थापनानन्तरं यदा तस्य देवस्य प्रतिष्ठा अभवत् तदा कः मन्त्रः उच्चार्यः देवविशेषस्य कृते, किञ्च तेन मन्त्रेण सह यदा पूजनं क्रियते तस्मिन् पूजनकाले कानि वस्तूनि बलिरूपेण तस्मै देवाय प्रत्यर्पणीयानि इति एतत् सर्वं प्रपञ्चं पाठेऽस्मिन् भवता ज्ञातुं शक्यते। अथ च तदतिरिच्य शिलान्यासाय प्रयुक्ताः याः शिलाः, तासां शिलानां किं स्वरूपं, कथं च कलशस्थापनम् इति एतत् सर्वं पाठेऽस्मिन् विद्यते, यस्य ज्ञानेन असौ कर्मकाण्डीयः पक्षः स्फुटतया उद्भाव्यते, प्रकाशितो भवति। विविधवास्तुपदविन्यासः। यस्यां भुवि वास्तुनिर्माणम् अपेक्षते सा भूमिः शुद्धाकार्या, अर्थात् तस्याम् आयताकारक्षेत्रं वर्गाकारक्षेत्रं वा अङ्कयित्वा निर्धारणीयम्। कदाचित् वृत्ताकारक्षेत्रं त्रिभुजाकारक्षेत्रमपि वास्तुनिर्माणाय उपयुज्यते। ततः इदं क्षेत्रं 64 पदैः भागैः खण्डैर्वा विभज्यते चेत् इदं 64 वास्तुपदचक्रम् इति अभिधीयते। यदा इदमेव क्षेत्रं 81 पदैः विभज्यते चेत् तत् 81 वास्तुपदचक्रम् इति अभिधीयते। इदमेव क्षेत्रं यदा शतसंख्यकैः पदैः विभज्यते चेत् तत् शतपद वास्तुचक्रम् इत्याचक्षते। इत्थं विविधानि वास्तुपदचक्राणि वास्तुशास्त्रीयग्रन्थेषु उपलभ्यन्ते। भूक्षेत्रस्य एतादृशः विशिष्टः विभागः वस्तुतः वास्तुविशेषमाश्रित्यैव कृतो विद्यते। अर्थात् यदि पुरस्य ग्रामस्य वा निर्माणं विधेयं तर्हि शतपदवास्तुचक्रं विरच्यते, किन्तु यदि देवालयस्य निर्माणमपेक्षते तर्हि 64 वास्तुपदचक्रम्, एवं यदि गृहस्य निर्माणमपेक्षते तर्हि 64 वास्तुपदेन सह 81 वास्तुपदचक्रं च विधेयं भवति। तथा हि विश्वकर्मा 81 पदं वास्तु गृहकर्मणि शस्यते 64 पदे वास्तु प्रासादे देवभूभुजाम् इति। ग्रन्थेऽस्मिन् मुख्यतया 64 वास्तुपदचक्रस्य 81 वास्तुपदचक्रस्य च वर्णनं कृत्वा तत्रस्थदेवानां पूजनादिकं शिलान्यासानुष्ठानक्रमे निरूपितमस्ति। 64 वास्तुपदचक्रं, तत्र आदौ 64 वास्तुपदचक्रस्य निरूपणक्रमे चक्रेऽस्मिन् देवानां स्थितिः एवं निरूपिता अस्ति। शिरोभागे स्थितो वह्नि, मुखे आपस्तने यमः, आपवत्सश्चोत्तरस्यां सव्यमार्गसमाश्रितः, पर्जन्याद्यास्तथा नासा दृक्षोरस्थलां सगाः, सत्याद्या पञ्च च भुजे विन्यस्य पुरुषोत्तमे,
हस्ते सविता सावित्री वितथोऽथ गृहक्षतः पार्श्वे जठरे विवस्वांश्च आस्थितः परितः सदा उरूजानु जङ्घस्फिचो यमाद्यैः परिवेष्टिताः एते दक्षिणपार्श्वस्था वामपार्श्वे तथैव च शेषादण्डजयन्तौ च मेढ्रे ब्रह्मा हृदि स्थितः पादे समाश्रित इति पितृभिः परिवारितः 40 पञ्चयुक्ताः परितो ब्रह्मणस्ततः 64 वातौ देवा ब्रह्मादयस्तथा। यस्मिन् क्षेत्रे गृहनिर्माणमपेक्षते शिलान्यासकर्मणे तस्मिन् आदौ 64 पदात्मकः विभागः कार्यः। पुनः वास्तुपुरुषस्य अधोमुखस्थस्य ईशानदिशि मुखादारभ्य देवानां स्थापना कार्या। तदर्थम् आदौ शिरोभागे वह्निदेवस्य अग्निदेवस्य स्थापना करणीया। मुखे आपः अर्थात् आपदेवः, स्तने यमः, उत्तरदिशि स्तने नाम वामस्तने आपवत्सः स्थापनीयः। पर्जन्यादिदेवाः क्रमशः वास्तुपुरुषस्य नासिकायां, नेत्रयोः, कर्णयोः, उरसि, स्कन्धयोः च विराजन्ते। सत्यादि पञ्चदेवानां स्थापना भुजयोः विधेया। हस्तयोः सूर्य सावित्री वितथ गृहक्षतान् देवान् विन्यसेत्। पार्श्वयोः उदरे च विवस्वान् इत्यादि देवाः भवन्ति। उरु, जानु, जङ्घा, स्फित्सु यमादिदेवानां दक्षिणपार्श्वे पादयोः पित्र्यादिदेवानां स्थापना कार्या। शेषदण्डायुधजयन्ताः मेढ्रे वसन्ति। हृदये ब्रह्मणः वासो भवेत्। एवं क्रमेण प्रायः 45 देवाः ब्रह्माणं परितः सन्निकटे भवन्ति। ततः बहिः विदिक्षु 8 दिक्पालाः विन्यस्ताः भवन्ति। ततः चरकी, विदारी, पूतना, पापराक्षसीनामपि विदिक्षु स्थापनां कुर्यात्। वास्तुपदेऽस्मिन् कोष्णेषु कोष्ठकेषु च सम्भूय 16 देवानां वासः सार्धपदेषु भवति। 20 देवानां वासः सम्पूर्णपदेषु भवति। अतस्ते द्विपदा इत्यपि उच्यन्ते। इदं 64 वास्तुपदचक्रं कथं निर्मेयम् इति आशङ्कायाम् उच्यते यत् पूर्वापराभिः नवरेखाभिः शिराभिः वा एवमेव नवभिः याम्योत्तराभिः शिराभिः वा निर्मीयते। काः ताः शिराः इति उच्यते। पूर्वापराः याः शिराः ता एवं सन्ति: श्रिया, यशोवती, कान्ता, सुप्रिया, परा, शिवा, सुशोभा, साधना एवं इभा। अथ च याः याम्योत्तराः शिराः तास्तु क्रमशः धन्या, धरा, विशाला, स्थिरा, रूपा, गदा, निशा, विभवा एवं प्रभवा भवन्ति। तथा हि श्रिया, यशोवती, कान्ता, सुप्रिया, पिपरा, शिवा, सुशोभा, साधना, ज्ञेया तथेभा नवमी स्मृता, पूर्वापरा तथा ह्येता 64 पदे स्मृताः। धन्या, धरा, विशाला च, स्थिरा, रूपा, गदा, निशा, विभवा, प्रभवा चान्या, सौम्या, सौम्याश्रिता शिरा इति। एताभिः शिराभिः पदानाम् 8 अष्टकाः आर्च्याः 64 वास्तुपदचक्रे। पदस्य 8मो भागः मर्म इत्याख्येन व्यपदिश्यते। याः रेखाः शिराः वा कथिताः तासां मानं कियत् भवति इति जिज्ञासिते सति उच्यते यत् एकस्य पदस्य कोष्ठकस्य वा यावद् विस्तृतिमानं तत् तुल्यम् अङ्गुलात्मकं प्रमाणम् एकस्य वंशस्य कार्यम्। किञ्च वंशविस्तृतेः सार्धैकगुणम् एकस्याः शिरायाः विस्तृतिमानम् आलेख्यम्। यावन्मानानि 64 वास्तुपदचक्रे शिरावंशमर्माणां भवन्ति तावन्ति एव 81 वास्तुपदचक्रेपि एतेषामेव शिरादीनां कार्याणि। 81 वास्तुपदचक्रम्। अस्मिन् चक्रे 81 पदानि 9 कोष्ठकानां नवकेन निर्मीयन्ते। 81 वास्तुपदचक्रं भवतु, 64 वास्तुपदचक्रं भवतु अथवा यत्किमपि चक्रं, तस्य निर्माणाय आदौ सुवर्णशलाकया प्रथमां रेखां निर्माय ततः पिष्टादिभिः सूत्रम् आलोड्य तेन सूत्रेण पूर्वापराः याम्योत्तराश्च रेखाः विन्यसनीयाः। 81 वास्तुपदे ताः पूर्वापराः याम्योत्तराश्च याः रेखाः संख्यायां 10 भवन्ति। नाम 10 पूर्वापराः एवं 10 याम्योत्तराः। तथा हि 81 पदं कुर्याद्रेखाभिः कनकेन च पश्चात् पिष्टेन चालिख्य सूत्रेणालोड्य सर्वतः 10 पूर्वायता रेखा 10 चोत्तरायताः सर्वा वास्तुविभागेषु विज्ञेया नवकाः नव इति।
चक्रेऽस्मिन् याः पूर्वापरारेखाः ताः क्रमशः एवं सन्ति: शान्ता, यशोवती, कान्ता, विशाला, प्राणवाहिनी, सती, सुमना, नन्दा, सुभद्रा एवं सुस्थिता। याश्च याम्योत्तराः रेखाः 81 वास्तुपतिचक्रे ताः क्रमेण हिरण्या, सुव्रता, लक्ष्मी, विभूति, विमला, प्रिया, जया, काला, विशोका, इन्द्रा च। कस्यचिदपि वास्तुचक्रस्य कश्चन आलेखननियमः भवति। तदनुसारेण ब्राह्मणः शिरः संस्पर्शयन्, क्षत्रियः नेत्रे संस्पृशन्, वैश्यः उरु स्पृशन् एवं शूद्रः पादौ स्पृशन् चक्रस्य लेखनं विदध्यात्। ततः लेखनाय अङ्गुष्ठेन मध्यमया प्रदेशिन्या वा सुवर्णशलाकां, रौप्यशलाकां, मणिं वा गृहीत्वा तया शलाकया अथवा तदभावे सति पुष्प, दधि, अक्षतैषिः अथवा तदभावे सति पुष्प, दधि, अक्षतांश्च मेलयित्वा तेन चक्रम् आलेख्यम्। तथा हि वर्णानुपूर्व्येण तथा अङ्गस्पर्शनकं परं विप्रस्पृष्ट्वा तथा शीर्षं चक्षुक्षत्रियकस्तथा वैश्यश्चोरु च शूद्रश्च पादौ स्पृष्ट्वा समारभेत्। अङ्गुष्ठकेन वा कुर्यान् मध्याङ्गुल्या तथैव च प्रदेशिन्या ह्यपि तथा स्वर्णरौप्यादिधातुना मणिना कुसुमैर्वापि तथा दध्यक्षतैः फलैः इति। शिराभिः 81 पदचक्रस्य आलेखनात् परम् अयं प्रश्नः मनसि जागर्ति यत् 64 वास्तुपदापेक्षया चक्रेऽस्मिन् 17 पदानि अधिकानि भवन्ति। अस्यां स्थितौ अत्र कोष्ठेषु देवानां स्थापनं कथं भवेत्? अथ च कस्याः दिश आरभ्य कस्य च देवस्य लेखनं कार्यम् इति जिज्ञासायाम् उच्यते यत् शिखी चैकपदं प्रोक्तः, परजन्यश्च तथैव च, जयन्तो कुलिशो सूर्यः, सत्यः भृशो द्विकोष्ठकाः, पदैकमन्तरिक्षस्तु वायुश्चैकपदस्मृतः, पूषा चैकपदो ह्यस्मिन्, द्विपदो वितथस्तथा, द्विपदौ दक्षिणाशास्थौ गृहक्षतयमाबुभौ, गन्धर्वभृङ्गराजौ तु द्विपदौ परिकीर्तितौ, मृगः पितृगणश्चैव दौवारिकश्चैकपादकः, सुग्रीवपुष्पदन्तौ च द्विपदौ वरुणस्तथा, असुरश्च तथा शोको द्विपदाः परिकीर्तिताः, पापो रोगो अहिर्बुध्न्यो त्रयश्चैकपदस्मृताः, मुख्यभल्लाटसोमाख्यास्त्रयस्ते त्रिपदाः मदाः, सर्पश्च द्विपदः प्रोक्तो यतितिश्च तथैव च, यतिश्चैकपदा प्रोक्ता द्वात्रिंशद्बाह्यतस्थिताः इति। अर्थात् ईशाने शिखिपरजन्यौ एकैकस्मिन् पदे भवेताम्। जयन्त, कुलिशायुध, सूर्य, सत्य, भृशाः द्वयोः द्वयोः पदयोः भवेयुः। अन्तरिक्ष, वायु, पूषाः एकैकस्मिन् पदे स्युः। वितथश्च पदद्वये स्यात्। इत्थमेते देवाः ईशानात् अग्निकोणं यावत् स्थिताः भवन्ति। दक्षिणे गृहक्षत, यम, गन्धर्व, भृङ्गराजाः द्वयोः द्वयोः पदयोः तिष्ठन्ति। नैऋत्ये मृग, पितृ, दौवारिकाः एकैकस्मिन् पदे भवन्ति। पश्चिमे सुग्रीव, पुष्पदन्त, वरुण, असुर, शोकाः द्वयोः द्वयोः पदयोः तिष्ठन्ति। वायव्ये पाप, रोग, अहिर्बुध्न्याः एकैकस्मिन् पदे स्थाप्याः। उत्तरे मुख्य, भल्लाट, सोम, सर्प, अदितयः द्वयोः द्वयोः पदयोः न्यस्तव्याः। ततः एकस्मिन् कोष्ठके दितेः वासः भवति। अतः परं मध्यस्थब्रह्मणं परितः ईशानादिषु स्थितदेवानां व्यवस्था निरूप्यते। ईशानादिचतुष्कोणे संस्थितान् पूजयेद्बुधः, आपश्चैवाथ सावित्रो जयो रुद्रस्तथैव च, तदन्तगाश्चैकपादान् ईशानादिषु विन्यसेत्, अर्यमा त्रिपदः पूर्वे सविता च तथैकपात्, विवस्वांस्त्रिपदो याम्ये इन्द्रश्चैकपदस्तथा, नैऋत्ये पश्चिमे मित्रः त्रिपदः परिकीर्तितः, वायव्ये राजयक्ष्मा च एकपादः प्रकीर्तितः, उत्तरे त्रिपदा पृथ्वी धरायश्चैकपात् तथा इति। मध्ये 9 कोष्ठकेषु ब्रह्मणः स्थापना करणीया। ईशानादि 4 कोणेषु एतेषां देवानां पूजा विधेया। ईशाने आपः, आग्नेये सावित्रः, नैऋत्ये जयः एवं वायव्ये रुद्रः निवेशनीयः। तदनु पूर्वे 3 पदेषु अर्यम्णः,
आग्नेये एकस्मिन् पदे सवितुः, दक्षिणे त्रिषु पदेषु विवस्वतः, नैऋत्ये एकस्मिन् पदे इन्द्रस्य, पश्चिमे एकस्मिन् पदे मित्रस्य, वायव्ये एकस्मिन् पदे राजयक्ष्मणः, उत्तरे त्रिषु पदेषु पृथ्वीधरस्य, एवं ईशाने एकस्मिन् पदे आपवत्सस्य स्थापनं कृत्वा पूजनं विधेयम्। वंशमर्मस्थानानि। वास्तुपदचक्रे देवानां स्थापनात् परं देवविशेषात् देवविशेषं यावत् षट् सूत्राणि निर्मेयानि। एतेषां वंश दुर्जेय वा इति संज्ञा अभिधीयते। एतानि सूत्राणि कथम् आलेख्यानि इति जिज्ञासायाम् उच्यते। वंशानिमान् प्रवक्ष्यामि बहूनपि पृथक् पृथक्। वायुं यावत् तथा रोगात् पितृभ्यः शिख्यस्तथा, मुख्यात् भृङ्गस्तथा शोकात् वितथं यावदेव तु सुग्रीवाददितिं यावत् भृङ्गात् परजन्यमेव च। एते वंशाः समाख्याताः क्वचित् दुर्जय एव तु एतेषां यस्तु सम्पातः पदमध्ये समन्ततः। एतत् प्रवेशमाख्यातं त्रिशूलं त्रिकोणकञ्च यत् स्तम्भन्यासेषु वर्ज्यानि तुलाबन्धेषु सर्वदा। अर्थात् वायोः रोगपर्यन्तं यत् सूत्रं तत् प्रथमः वंशः भवति। पितृदेवात् शिखिपर्यन्तं यत् सूत्रं तत् द्वितीयः वंशः भवति। मुख्यात् भृङ्गपर्यन्तं यत् सूत्रं तत् तृतीयः वंशः कथ्यते। शोकात् वितथपर्यन्तं यत् सूत्रं तत् चतुर्थः वंशः कथ्यते। सुग्रीवात् अदितिपर्यन्तं यत् सूत्रं तत् पञ्चमः वंशः इति। एवं भृङ्गराजात् परजन्यपर्यन्तं यत् सूत्रं तत् षष्ठः वंशः ज्ञेयः। वास्तुपदचक्रे देवानां वर्णाः पूजनञ्च। वास्तुपदचक्रे स्थितानाम् अर्यम्णादिदेवानां स्थापनार्थं सङ्केतरूपेण तत्तत् कोष्ठेषु तत्तद्देवसम्बन्धिवर्णाः कृष्णादयः पूर्यन्ते। ततः तेषां स्थापनां कृत्वा विविधमन्त्रैः पूजनं विधीयते। कस्मै देवाय कः वर्णः स्थाप्यः, कश्च मन्त्र उच्चार्यः इत्यत्र उपस्थाप्यते। तद्यथा अर्यमा कृष्णवर्णश्च अर्यम्नश्च बृहस्पतिः, सविता रक्तवर्णस्तु उपयामगृहीतकं, विवस्वाञ्छुक्लवर्णश्च विवस्वान्नादित्यमन्त्रतः, इन्द्रो रक्तेन्द्रसुत्रामा मन्त्रोऽयं समुदाहृतः, मित्रश्वेतश्च तन्मित्रं वरुणस्याभिचक्षयेत्विति। राजयक्ष्मा रक्तवर्णो ह्यभिगोत्राणि मन्त्रतः, पृथ्वीधरो रक्तवर्णः पृथिवीच्छन्दमन्त्रतः, आपवत्सः शुक्लवर्णो भव तन्नेति मन्त्रतः इति एवं क्रमेण अग्रेपि ज्ञेयम्। अर्थात् अर्यम्णे कृष्णवर्णः, अर्यम्णां बृहस्पतिमिन्द्रम् इति मन्त्रश्च, सावित्रे रक्तवर्णः, उपयामगृहीतोऽसि इति मन्त्रश्च, विवस्वते शुक्लवर्णः, विवस्वान्नादित्येषते इति मन्त्रश्च, इन्द्राय रक्तवर्णः, इन्द्रस्थुन्नां स्वहाम् इति मन्त्रश्च, मित्राय श्वेतवर्णः, तन्मित्रस्य वरुणस्याभिचक्षे इति मन्त्रश्च, राजयक्ष्मणे रक्तवर्णः, अभिगोत्राणि सहस्रगाः मानोदयो वीरः इति मन्त्रश्च, पृथ्वीधराय रक्तवर्णः, पृथ्वीच्छन्दोऽन्तरिक्षग्वं छन्दः इति मन्त्रश्च, आपवत्साय शुक्लवर्णः, भवतन्नस्य मनसौ सचेतसा वरेपसौ इति मन्त्रश्च, आपाय श्वेतवर्णः, आपो अस्मान्मातरः शुन्धयन्तु घृतेन नो इति मन्त्रश्च, सावित्रे श्वेतवर्णः, सविता त्वा सवानां सुवता इति मन्त्रश्च, जयाय श्वेतः, मर्माणि ते वर्मणाच्छादयामि इति मन्त्रश्च, रुद्राय रक्तवर्णः, सुत्रामाणं पृथिवीं द्यामनेहसग्वं इति मन्त्रश्च, शिख्यै रक्तवर्णः, तमीशानं जगतस्तष्ठुतस्पतिम् इति मन्त्रश्च, पर्जन्याय पीतवर्णः, महान् इन्द्रो नृवदा चर्षणिप्रा उत द्विबर्हा अमिनः सहोभिः इति मन्त्रश्च, जयन्ताय पीतवर्णः, धन्वनामा धन्वना जिञ्जयेम इति मन्त्रश्च, कुलिशायुधाय पीतवर्णः, महान् इन्द्रो वज्रहस्तः षोडशी शर्म यच्छतु इति मन्त्रश्च, सूर्याय रक्तवर्णः, सूर्यरश्मिर्हरिकेशः पुरस्तात् इति मन्त्रश्च, सत्याय श्वेतवर्णः, व्रतेन दीक्षामाप्नोति दीक्षामाप्नोति दक्षिणामिति मन्त्रश्च, भृशाय कृष्णवर्णः, भद्रं कर्णेभिः शृणुयाम देवा इति मन्त्रश्च, अंतरिक्षाय कृष्णवर्णः, वयग्वं सोमव्रते तव मनस्तनूषु विभ्रतः इति मन्त्रश्च, वायुदेवाय धूम्रवर्णः, आवायो भूषशुचिषा उषणः सहस्रन्ते नियुतो विश्ववारा इति मन्त्रश्च, पूष्णे
वितथाय शुक्लवर्णः सविता प्रथमे हना इति मन्त्रश्च। गृहक्षताय रक्तवर्णः सविता त्वा सवानां सुवता मग्निर्गृहीत्वा इति मन्त्रश्च। यमाय कृष्णवर्णः यमाय त्वा मखाय त्वा सूर्यस्य त्वा तपसे इति मन्त्रश्च। गन्धर्वराजाय रक्तवर्णः प्रचद्वोचेदमृतं तु विद्वान् गन्धर्वो धाम विभूतं गुहासत इति मन्त्रश्च। भृङ्गराजाय कृष्णवर्णः सुपर्णः पारजन्यः इति मन्त्रश्च। मृगाय प्रीतवर्णः तद्विष्णोः परमं पदं सदा इति मन्त्रश्च। पितृगणाय रक्तवर्णः पितृभ्यः स्वधायेभ्यः इति मन्त्रश्च। दौवारिकाय च रक्तवर्णः द्रविणोदः पिपीषति जुहोत प्रचतिष्ठत इति मन्त्रश्च। सुग्रीवाय शुक्लवर्णः सुषुम्णः सूर्यरश्मिश्चन्द्रमा गन्धर्वास्तस्य इति मन्त्रश्च। पुष्पदन्ताय रक्तवर्णः नक्षत्रेभ्यः स्वाहा इति मन्त्रश्च। वरुणाय शुक्लवर्णः मित्रावरुणाभ्यां त्वा इति मन्त्रश्च। असुराय रक्तवर्णः ये रूपाणि प्रतिमुञ्चाना असुरा सन्तस्वधया चरन्ति इति मन्त्रश्च। शोकाय कृष्णवर्णः असावे स्वाहा वसवे स्वाहा इति मन्त्रश्च। पापयक्ष्मणे पीतवर्णः सूर्यरश्मिः हरिक्ये च पुरस्तात् इति मन्त्रश्च। रोगाय रक्तवर्णः शिरो मे श्रीर्यशो मे इति मन्त्रश्च। अहिर्बुध्न्याय रक्तवर्णः नमोस्तु सर्पेभ्यो ये के च इति मन्त्रश्च। मुख्याय रक्तवर्णः ईशे त्वार्जेत्वा इति मन्त्रश्च। भल्लाटाय कृष्णवर्णः वण्महां असि विडादित्या महां असि इति मन्त्रश्च। सोमाय श्वेतवर्णः वयं सोमव्रते तव इति मन्त्रश्च। सर्पाय कृष्णवर्णः उदुत्तिञ्जातवेदसन्देवं वहन्ति इति मन्त्रश्च। आदित्यै पीतवर्णः उतानो हिर्बुध्न्यः शृणोत्वज एकपात् इति मन्त्रश्च। दित्यै पीतवर्णः अदितिर्द्यौः इति मन्त्रश्च। इत्येवं क्रमेण देवानां विविधवर्णाः पूर्यन्ते, मन्त्रैः पूजनञ्च विधीयते। ततः चक्रात् बहिः चतुर्षु कोणेषु चरकी विदारी पूतना पापराक्षसीनां तथा ततः बहिः पूर्वादिदिक्षु क्रमशः स्कन्धघटी अर्यमा जम्भक पिलिपिच्छानां ततः तस्मात् बहिः पुनः ईशानादिक्रमेण भीमरूप त्रिपुरारी अग्निजिह्व करालाणाम् एवं अन्तिमे पूर्वादिक्रमेण हेतुक अग्निवेताल काल अजैकपादानां स्थापनं पूजनञ्च विधेयम्। एतैः मन्त्रैः एतेषां देवानां षोडशोपचारैः विधिवत् पूजनं करणीयं। पूजनकाले एतेभ्यः देवेभ्यः विविधवस्तूनि बलिरूपेण समर्पणीयानि भवन्ति। वास्तुपदचक्रस्थदेवेभ्यः बलिनिरूपणम्। कस्मै देवाय किं वस्तु बलिरूपेण प्रत्यर्पणीयम् इति जिज्ञासिते सति अवदद्ग्रन्थकारः यच्चतुष्षष्टिपदे पीते एकाशीतिपदेऽपि वा वास्तुमण्डलदेवेभ्यो बलिं दद्यात् विधानतः कृतान्नं शिखिने दद्यात् परजन्याय सोत्पलं जयन्ते दधिवास्तूकं बलिं दद्यात् विचक्षणः कुलिशायुधाय पञ्चरत्नं पौष्टिकसम्भवं कौशं सूर्याय गोधूमं सगुडापूपसक्तैः सत्याय घृतगोधूमं मत्स्यान्नं च भृशाय च अन्तरिक्षाय शष्कुली मांसं वापि च शाकुनं वायवे सक्तवः प्रोक्ताः पूष्णे लाजा स्मृता बुधैः वितथाय चणकान्नं च मध्वन्नं गृहक्षते यमाय पिशितान्नं तु गन्धर्वाय गन्धोदनं भृङ्गराजाय मेषस्य जिह्वायाश्च बलिं हरेत् मृगाय यावकं दद्यात् बलिं नीलपदस्तथा पितृभ्यः कृशरान्नं च तथा दौवारिकाय च इत्येवं क्रमेण अग्रेपि अवगन्तव्यम्। अर्थात् शिख्यै घृतान्नस्य पर्जन्याय उत्पलसहितस्य घृतान्नस्य उत्पल इति हिंदी भाषायां मखाना इति उच्यते। जयन्ताय वास्तूकदध्योः बलिं दद्यात् कुलिशायुधाय पञ्चरत्नस्य पौष्टिकान्नस्य च सूर्याय कौशस्य गोधूमस्य सगुडापूपसक्तस्य च सत्याय घृतगोधूमस्य मत्स्यान्नस्य च बलिं दद्यात् भृशाय मत्स्यान्नस्य अन्तरिक्षाय शष्कुल्याः शाकुनमांसस्य च वायवे सक्तोः पूष्णे लाजायाश्च बलिं दद्यात् वितथाय चणकान्नस्य गृहक्षते मध्वन्नस्य यमाय पिशितान्नस्य गन्धर्वाय गन्धोदनस्य भृङ्गराजाय
मेषजिह्वायाश्च बलिं दद्यात्। मृगाय यावकस्य, पितृभ्यः नीलपदस्य, दौवारिकाय कृशरान्नस्य, सुग्रीवाय दन्तकाष्ठस्य, कृष्णपिष्टस्य च बलिं दद्यात्। पुष्पदन्ताय यावकस्य, वारुणाय आनूपस्य, सुरायाः बलिं यच्छेत्। शोषाय घृतौदनस्य, यक्ष्मणे गोधायाः, रोगाय घृतमोदकस्य, अहये फलपुष्पाणां, नागकेशरस्य बलिं दद्यात्। शिलान्यासाय शङ्कुशिलयोः प्रमाणानि। शिलान्यासे शङ्कोः आरोपणं सर्वाधिकमहत्त्वपूर्णं वर्तते। अतः आदौ शङ्कोर्ज्ञानं विधेयम्। न्यग्रोध, अश्वत्थ, बिल्व, खदिर, शमी, उदुम्बर, देवदारु, क्षीरी स्वदेशोत्पन्नद्रुमाणाम् एव शङ्कुः निर्मेयः। केषाञ्चन मते ब्राह्मणादिवर्णानुसारं शङ्कोः मानं भिन्नं भिन्नं भवति, किन्तु सामान्यतः सर्वेभ्यः 12 अङ्गुलप्रमाणात्मकः शङ्कुरेव स्वीकर्तव्यः। अमुं शङ्कुं सम्पूज्य शिलायाः ध्रुवे भूमिं खात्वा शङ्कुरयं प्रतिष्ठापनीयः। वास्तुमण्डले ईशानादिकोणेषु प्रादक्षिण्येन अर्थात् दक्षिणावर्तक्रमेण चतुर्णां शङ्कूनाम् आरोपणम् अमुं मन्त्रम् उद्गिरन् कार्यम्। विशन्तु भूतले नागाः लोकपालाश्च सर्वशः, अस्मिन् गृहेव तिष्ठन्तु आयुर्बलकराः सदा इति। शिलान्यासाय आदौ चतस्रः अखण्डिताः सुदृढाश्च शिलाः क्रमशः नन्दा, सुभगा, सुमङ्गली, भद्रङ्करी च नेयाः। तत्र नन्दायां वृषपादम् अङ्कयित्वा ईशाने स्थाप्य, सुभगा अश्वपदाङ्किता अग्निकोणे संस्थाप्य, सुमङ्गली नैऋत्ये पुरुषपादाङ्किता सुस्थाप्य, एवं भद्रङ्करी नागपादाङ्किता वायव्यां स्थापनीया भवति। कलशस्थापनं वास्तुपूजनं च एवं प्रकारेण शुभाशुभकालं शुभाशुभशकुनं च सुविचार्य ततः गृहारम्भे गृहकर्ता प्रवर्तयेत्। गृहारम्भे आदौ यस्यां भुवि वास्तुनिर्माणं कार्यं तस्यां कलशस्थापनं वास्तुपूजनं च विधेयं भवति। यस्यां भुवि पूजनं विधेयं पूजनात् प्राक् तस्याः संस्कारो विधेयः, अर्थात् कुश, कास, दूर्वादीन् उत्पाट्य सम्मार्ज्य च भूमिः समाकार्य। ततः अभीष्टे दिने शुभमुहूर्ते तस्यां गोमयेन लिप्तायां भूमौ विघ्नहर्तुः भगवतोः गणेशस्य आराधना, अष्टकमलदलोपरि कलशस्थापनं, नवग्रहादिस्थापनं च कार्यम्। रक्तवस्त्रावेष्टिते कलशे सुवर्ण सर्वधान्य सर्वौषधि पुष्पाणि च संस्थाप्य वरुणादिदेवानां पर्वत वन नदी सकर्णिक पृथिवीनाम् आवाहनं करणीयम्। ततः तान् सर्वान् सम्पूज्य 10 दिक्पाल, यक्ष, नाग, कुलदेवतानां पूजनं बलिविधिश्च अनुष्ठेयः। ततः रुद्रसूक्तं जप्त्वा कलशे वासुदेवस्य च स्थापना विधेया, पूजनं च कर्तव्यम्। भूमौ वास्तुपुरुषस्य लेखनं पिष्टातकैः तण्डुलैः वा सर्पाकारं करणीयम्। उक्तं हि विश्वकर्मणा इति प्रार्थ्य ततो भूमौ संलिखेत् वास्तुपुरुषं पिष्टातकैर्तण्डुलैर्वा नागरूपधरं विभुम्। अर्थात् भूमौ पिष्टातकैः तण्डुलैर्वा नागरूपात्मकं व्यापकं वास्तुपुरुषं वास्तुदेवं लिखेत्, रचयेत्। तत्पश्चात् वास्तुपुरुषस्य आवाहनं पूजनं च कार्यम्। तद्यथा आवाहयेत् वेदमन्त्रौ पूजयेच्च स्वशक्तितः। आवाहयाम्यहं देवं भूमिस्थं च अधोमुखं, वास्तुनाथं जगत्प्राणं पूर्वस्यां प्रथमाश्रितं। विष्णोरराटेति मन्त्रेण पूजयेत् सर्पनायकं, नमोऽस्तु सर्वेभ्यो इति वा पूजयेत् स्वशक्तितः। कुक्षिप्रदेशे निखनेद् वास्तुनागस्य मन्त्रतः इति। स्वशक्तितः अर्थात् स्वसामर्थ्यानुसारेण वेदमन्त्रैः वास्तुपुरुषम् आहूय पूजनं विधेयम्। आवाहनस्य मन्त्रम् उक्त्वा पूर्वस्यां दिशि अधोमुखं भूमिस्थं जगत्प्राणं वास्तुनाथं देवम् अद्य अहं त्वाम् आवाहयामि इति प्रार्थयेत्। ततः विष्णोरराटमसि इति मन्त्रेण उत नमोऽस्तु सर्पेभ्यो इति मन्त्रम् उद्गीर्य राहोः कुक्षिद्दि दिशि निखनेत् आरम्भयेत्। एवं वास्तुपूजनं कलशस्थापनं संक्षिप्ततया उक्तम्। निष्कर्षः: आदौ वास्तुनिर्माणाय या भूमिः चिता सा 64 पदैः अथवा 81 पदैः अथवा षड्भिः पदैः विभजनीया। तत्र प्रासादनिर्माणाय
अर्थात् राजप्रासादस्य निर्माणं भवतु अथवा देवप्रासादस्य निर्माणं भवतु तदर्थं 64 वास्तुपदचक्रम् एवं गृहस्य निर्माणाय अथवा नगरस्य निर्माणाय 81 वास्तुपदचक्रं विशिष्य विलिख्यते। तत् चक्रं निर्माय देवानां स्थापना ईशानदिशा आरभ्य विधेया। वास्तुपुरुषस्य मुखे अर्थात् ईशानदिशि अग्नेः, ततः स्तने आपस्य एवं क्रमेण अग्रे देवानां स्थापना विधेया। 64 वास्तुपदचक्रस्य निर्माणं 9 शिराभिः एवं 81 वास्तुपदचक्रस्य निर्माणं 10 शिराभिः भवति। एताः शिराः पूर्वापरक्रमेण एवं याम्योत्तरक्रमेण स्थिताः भवन्ति। ततः उभयोश्चक्रयोः एकस्मात् देवविशेषादारभ्य अपरं देवविशेषं यावत् 6 सूत्राणि नीयन्ते। एतानि सूत्राणि वंश इति संज्ञया अभिधीयन्ते। एते वंशाः पदमध्ये यत्र यत्र सम्पादिताः भवन्ति तत्र मर्मस्थलं मर्मस्थानं वा इति उच्यते। तस्मिन् मर्मस्थले मर्मस्थाने वा स्तम्भारोपणं, कीलारोपणं, अशुचिभाण्डानां स्थापनं, द्वारस्थापनं च न विधेयम्। चक्रेषु ये देवाः स्थापिताः तेषां ज्ञानं कथं सम्भवेत्? तेषां ज्ञानं तु तत्र तस्मिन् पदे स्थितवर्णेन ज्ञातुं शक्यते। अतः यथा अर्यम्णः स्थापना यदि क्रियते चेत् तदर्थं कृष्णवर्णः तस्मिन् पदे पूरणीयः। एवं क्रमेण समेषां देवानां कृते विविधवर्णाः तत्तत्पदेषु पूर्यन्ते। तदनन्तरं देवानां वर्णद्वारा प्रतिष्ठां कृत्वा विविधमन्त्रैः तेषां पूजनं विधेयं। ततः पूजनानन्तरं तेभ्यः देवेभ्यः विविधवस्तूनां बलिरूपेण प्रत्यर्पणमपि करणीयं भवति। शिलान्यासाय नन्दादिशिलाः अथ च शङ्कोः आरोपणं करणीयं भवति। ततः वास्तुदेवं कलशं च सम्पूजयेत् इति धन्यवादः।